राहुल सांकृत्यायनम अधिकृत्य अस्मिन् व्याख्याने किंचिदहम् वदिष्यामि। समयस्तु स्वल्प एव महान् पंडितः अयम् वर्तते, महापंडितः वर्तते, अत्यन्तम् अलोकसामान्यम् अद्भुतम् तस्य चरित्रम् वर्तते, तस्य यथामति यथाशक्ति किंचित् चर्चा मया विधीयते। राहुल सांकृत्यायनः त्रिनवत्युत्तर अष्टादश शत तमे वर्षे जनिम लेभे, 1893 वर्षे जनिम लेभे, त्रिषष्ट्युत्तर ऊनविंश शत तमे वर्षे असौ दिवंगतः, 1963 मध्ये असौ दिवंगतः। अलोक सामान्यं तस्य चरितं वर्तते, एतादृशः महापुरुषः एतादृशश्च पंडितः वस्तुतः अन्यः कदाचित् नैव संजातः इति अहं मन्ये। हिंदी भोजपुरी सहिता पाली उर्दू फारसी अरबी तमिल कन्नड भोट सिंहली फ्रेंच आंग्ली रशियाद्या षट्त्रिंशत् भाषा असौ सुखम वेत्ति स्म। 36 लैंग्वेजेस ही न्यू, 36 भाषाएं जानते थे और उनमें व्यवहार भी करते थे। षट्सु भाषासु लेखनम तस्य प्रावर्तत, हिंदी संस्कृत भोजपुरी पाली नेपाली तिब्बतीषु तेन लेखनम विहितम्। तत्र हिंदी भाषायां प्रचुरं लेखनं वर्तते, संस्कृतेपि तस्य काव्यानि साहित्यं च वर्तते, तच्च साहित्यं तस्य संस्कृते यद् वर्तते तत् प्रायशः न ज्ञायते इति महान् प्रमादः अस्माकं वर्तते संस्कृतज्ञानां। वस्तुतः बहूनि तस्य काव्यानि लुप्तानि संस्कृते। यद् रक्षितं तत् हिंदी भाषायां मदीया जीवन यात्रा, मेरी जीवन यात्रा इति बृहत् पुस्तकं तस्य वर्तते, तत् परिशिष्टत्वेन किञ्चित् किञ्चित् तत्र तस्य दैनन्दिन्याः अंशाः संस्कृते ये विरचिताः ते उद्धृताः सन्ति। समग्रा दैनन्दिनी अपि इदानीं तस्य या संस्कृते लिखिता आसीत् तेन कारागारे सा न प्राप्यते, महान् विनाशः सञ्जातः। राहुल साहित्यस्य संस्कृते विरचितस्य इति वस्तुतः काचन परिदेवना वर्तते, किन्तु इदानीं तु किमपि कर्तुं न शक्यते। असौ स्वतंत्रता संग्राम सेनानी राष्ट्रभक्तः आसीत्, असकृत् ब्रिटिश शासनेन कारागारे निक्षिप्तः, महतीः यात्रा असौ सेहे। अनन्तरं च भारतीयस्य महाद्वीपस्य अथवा एशिया महाद्वीपस्य इतिहासज्ञः पुरातत्वविद् असौ अप्रतिमः पुरातत्ववेत्ता इतिहासज्ञश्च आसीत्, महापंडित इति उपाधिम असौ लेभे, काशीस्थ पंडित सभाया सभया अयम उपाधि तस्मै प्रदत्तः। यदा असौ सप्तत्रिंशत् वर्षीयः केवलम आसीत्, तिब्बत यात्रायां गतः आसीत्, उपाधि प्राप्तये असौ काश्यां नैव उपस्थितः। तिब्बत देशे पाण्डुलिपीनां संग्रहाय तत्र महत् महान्तम् उद्यमं करोति स्म। तदानीन्तने काले काशीपण्डितसभा महापण्डितेति उपाधिं तस्मै प्रादात्। को नाम महापण्डितः इति लक्षणं तैः पण्डितैः न कृतं, मया किञ्चित् लक्षणं विचारितम्। यः एकस्य देशस्य एकस्याः भाषायाः शास्त्रपरम्परायां निष्णातः स्यात्, एकस्य कस्यचित् देशस्य संस्कृतौ तस्य देशस्य ज्ञानपरम्परासु वा निष्णातः स्यात्, स तु पण्डितः भवितुम् अर्हति। किन्तु यः नानाभाषाणां नानाशास्त्रपरम्परासु निष्णातः स्यात्, नानादेशानां नानासंस्कृतिषु अभिनिविष्टः स्यात्, सम्यक् च ताः जानाति अधीते विश्वसंस्कृते निर्माणे यस्य अनतिसाधारणम् अवदानं स्यात्, तादृशः पण्डितः महापण्डितः इति वक्तुं शक्यते। अस्माकम् अतिविस्तृते भारतीय इतिहासे द्वित्राः पञ्चशा एव तादृशाः महापण्डिताः सञ्जाताः, तेषां नामानि अहं नैव कीर्तयामि, विवादस्तत्र स्यात्, मम तत्र मतिर्काचन वर्तते। यद् दाराशिकोः किञ्चित् तादृशः पण्डितः, अल्बिरूनी तादृशः पण्डितः, मेक्समूलरः तादृशः महापण्डितः, संस्कृतपण्डितेषु कदाचित् गोपीनाथकविराजः, वासुदेवशरण अग्रवालः, एते द्वित्राः तादृशाः पण्डिताः सन्ति ये महापण्डितविरुदम् अर्हन्ति। किन्तु राहुलसांकृत्यायन यथा अयम् उपाधिः सृष्यति तथा कदाचित् अन्यस्मिन् नैव सृष्येत इति वस्तुतः अवधेयम् अत्र वर्तते।
अत्यन्तमेव सामान्ये परिवारे असौ आजमगढ़ जनपदे उत्तर प्रदेशे जनिम लेभे। विद्यालये केवलं उर्दू भाषाम् अधीते स्म। प्रायशः अष्टम कक्षा पर्यन्तं तस्य अध्ययनम् अभवत्। अनन्तरं कुत्रापि औपचारिकी शिक्षैव तेन नैव प्राप्ता। यः विश्वस्य महापण्डितः वर्तते, विश्वस्मिन्नपि विश्वे यस्य कीर्तिः प्रसरति, यदयं महापण्डितः कश्चन वर्तते, तेन वस्तुतः विद्यालयं यावदेव औपचारिकी शिक्षा अधीता। अनन्तरं कुत्रापि तेन शिक्षा कस्याञ्चिदपि संस्थायां तेन औपचारिकी शिक्षा नैव अधिगता। संस्कृतं तेन स्वप्रयत्नात् अधीतम्। तस्य कश्चन मातुल पितृव्यः आसीत्, सः संस्कृतपण्डितः आसीत्, तत्सकाशं तेन संस्कृतम् अधीतम्। अनन्तरं च दक्षिणेषु कस्माचित् पण्डितात् असौ शास्त्राणि अधीते स्म कियन्तं कालं यावत् इति ज्ञायते। अन्यथा तु तस्य अन्यथा शिक्षा न जाता, किन्तु शास्त्रज्ञः वर्तते, महापण्डितः वर्तते, नैयायिकः वर्तते, बोधन्यायस्य तादृशः पण्डितः द्वित्रान् विहाय अन्यः न वर्तते इत्यपि निश्चितम्। यायावरः सञ्जातः, गृहं त्यक्तम्। एकादशवर्षीयः यदा आसीत् तदा गृहं त्यक्तम्। अनन्तरं च एनं ग्रामं पुनः नैव आगमिष्यामि यावत् पञ्चाशद् वर्षीयः नैव स्याम् इति प्रतिज्ञातवान्। ब्रह्मचर्यं च चरन् विश्वस्मिन्नपि विश्वे देशे च सर्वत्र अटति स्म, अटाट्यां करोति स्म। तस्मिन्नेव उपक्रमे तेन नानाभाषाः, भारतस्य प्रायः सर्वाः भाषाः तेन अधीताः। तमिल, तेलुगु, कन्नड, मलयालम् इत्याद्याः भाषाः तेन दक्षिणे गत्वा तत्र अटनं कृत्वा अधीताः। बङ्गदेशे निवसता तेन बङ्गभाषा अधीता। एवमेव अन्याः भाषाः अपि तेन अभ्यस्ताः। एवमेव वैदेशिक्याः भाषाः अपि तेन अभ्यस्ताः। यदा अटनं करोति स्म तदा कश्चन परसाग्रामस्य महन्तः तं दृष्टवान्। अपूर्वः विग्रहः आसीत्। राहुल साङ्क्रत्यायनस्य यदि चित्राणि भवन्तः अवलोकयन्ति, कामदेवसदृशः विग्रहः वर्तते, अत्यन्तमेव कमनीयः, रम्या भव्या आकृतिः तस्य वर्तते। 6 फीट् ततोपि अधिकतरः तस्य दीर्घः कायः वर्तते। प्रांशुः आसीत्, अत्यन्तमेव आकर्षकं भव्यं तस्य व्यक्तित्वम् आसीत्। तं दर्शं तस्य व्याख्यानं च श्रावं असौ महन्तः अत्यन्तमेव आकर्षितः। मम देवालयम् आगत्य मम कार्यम् अवलोकयतु भवान्, अहं महन्तपदं भवते दास्यामि इति मुहुर्मुहु प्रलोभ्य तम् आनीतवान्। असौ किञ्चित् कार्यं तत्र निर्व्यूढवान्। तस्य ये न्यायालयप्रकरणानि आसन् तेषां निराकरणम् असौ तत्र कृतवान्। महन्तः अत्यन्तं प्रभावितः तस्य आचरणेन, शीलेन, सौजन्येन, तं वाञ्छति। किन्तु असौ तस्मिन् देवालये परसाग्रामे अनेन आकर्षणेन आगतवान् यत् यदत्र संस्कृतपुस्तकालयः स्यात्, अत्र अध्ययनं करिष्यामि। तत्र तु तथा किञ्चिदपि नासीत्, अत एव तत् स्थानमपि परित्यज्य पुनः अटाट्याम् आरेभे। मध्ये मध्ये असौ महन्तः पुनः सम्पर्कं करोति, पुनः आगच्छतु भवान्, प्रलोभयति। तेन आकर्षितः पुनः गच्छति। एदं द्वित्रिवारं पुनः गतवान्, तस्य कार्यं तत्र गत्वा निर्व्यूढवान्, पुनः तत्र तत् स्थानं त्यक्तवान्। एतादृशी यायावरी वृत्तिः तस्य राहुल साङ्क्रत्यायनस्य आसीत्। अद्वितीयो यायावरः आसीत्। आ कैलासात् आ कन्याकुमार्या समग्रस्य देशस्य अटाट्यामसौ नानावर्षाणि चकार। देशदेशान्तराणां लोकाचारान्, विचारान्, इतिहासांश असौ अधीतवान्। विदेशेष्वपि तथैव अटाट्यां कृतवान्। लाहोर नगरे अस्मिन्नेव क्रमे गतवान्। तत्र आर्यसमाजस्य साहित्यं वृषम् अधीतवान्। महर्षिदयानन्दस्य विचारैः प्रभावितः। अस्मिन्नेव काले असौ स्वतन्त्रतासङ्ग्रामे ये उपक्रमाः जायन्ते स्म तेभ्यः परिचितः, तत्र स्वकीयम् अवदानं दातुम् आरेभे। लाहोरनगरे शास्त्रिपरीक्षां दास्यामि इति सङ्कल्पः तेन कृतः। परीक्षापि दत्ता, किन्तु परीक्षापरिणामे कोऽपि परीक्षार्थी नैव सफलः घोषितः इति तत् सः उद्यमोऽपि तेन त्यक्तः। अनन्तरं च श्रीलङ्कामसौ गतवान् 27 वर्षे। तत्र
विद्यालंकार विहारे त्रिपिटकानाम अध्यापनं करोति स्म। त्रिपिटकाचार्य इति उपाधि तत्र विहार वासिभ्य वासिना महास्थविरेण तस्मै प्रदत्तः। एतादृश अधिकारः त्रिपिटक साहित्ये बौद्ध साहित्ये तस्य वर्तते। तं च तेन च प्रभावितः असौ महास्थविरः तस्मै एनम् उपाधिं प्रददात्। अनन्तरं च त्रिवारम् असौ श्रीलंका देशं गतवान्। तत्रत्याः जनाः तस्य अध्ययनेन पाण्डित्येन वृषं प्रभाविताः उपसंपत्तेन तत्र गृहीताः। भिक्खु राहुल सांकृत्यायनस्तत्र सञ्जातः। वस्तुतः अप्रतिमं तस्य किञ्चित् असामान्यं चरित्रं वर्तते। तत्र वामपथ विचारैः अपि प्रभावितः, कम्युनिस्ट् पार्टी सदस्योऽपि जातः, काङ्ग्रेस् पार्टी सदस्योऽपि जातः। तत्रापि महान्ति कार्याणि तेन सम्पादितानि स्वतन्त्रतासङ्ग्रामे। अष्टाविंशत्युत्तर ऊनविंशशततमे वर्षे त्रिपिटकाचार्योपाधि तेन गृहीता। त्रिशतोत्तर ऊनविंशशततमे वर्षे उपसम्पद्ग्रहणं तेन विहितम्। अनन्तरं च लाहोर नगरे यदा असौ आसीत् ततः प्राक् षोडशोत्तर ऊनविंशशततमे वर्षे 1916 वर्षे तदा आर्यसमाजस्य साहित्यं तेन अधीतं। तत्र पुस्तकालयः सम्पन्नः पुस्तकालयः आसीत्। तत्र विद्वांसः अपि आसन्, आर्यसमाजीयः विद्वांसः तत्र आसन्। तेन इतिहास पुरातत्व संस्कृतिसम्बद्धं प्रचुरं साहित्यं तत्र तेन अधीतं। ज्ञानार्जनं तत्र तेन विहितं। भदन्तबोधायनः कश्चन पण्डितः भिक्षुः आसीत्, बौद्धभिक्षुः आसीत्। तेन बौद्धधर्मदर्शनस्य तेन विमर्शः तेन साकं कृतः। अनन्तरं च लुम्बिनी, कपिलवस्तु, सारनाथ, बोधगयादि बौद्धतीर्थानां यात्रा तेन कृता। इयं तस्य जीवनयात्रायाः किञ्चन कश्चन परिचयो मया अयं विधीयते। विविधवादानां सम्प्रदायानां च परिचयः तेन प्राप्तः। नेपालदेशस्य यात्रा कृता। अनन्तरं च द्वात्रिंशदुत्तर ऊनविंशशततमात् वर्षात् पञ्चत्रिंशदुत्तर ऊनविंशशततमं वर्षं यावत् 1932-1935 वर्षं यावत् असौ यूरोपदेशानां यात्रां भिक्खु जगदीशकश्यपेन सह कृतवान्। रूसदेशे सप्तत्रिंशदुत्तरतमे वर्षे चतुश्चत्वारिंशदुत्तर ऊनविंशशततमे वर्षे, अनन्तरं च द्विषष्ट्युत्तर ऊनविंशशततमे वर्षे 1937-1942-1962 इति वर्षेषु रूसदेशे प्रवासः तेन कृतः। तत्रापि मास्को विश्वविद्यालये
व्याख्यानानि अभवन् मास्को विश्वविद्यालये विजिटिंग प्रोफेसर असौ नियोजितः श्रीलंका देशस्य श्रीलंका विश्वविद्यालये संस्कृत विभागाध्यक्ष आचार्यश्च असौ नियोजितः भारतीयेषु विश्वविद्यालयेषु कुत्रापि लेक्चरर पदं नैव प्राप्तवान् यतो हि विद्यालयात् परं तस्य अध्ययनमेव नासीत् डिग्री एव नासीत् किन्तु ते वैदेशिकाः ते जानन्ति यत् कीदृशः अद्भुतः अयं पण्डितः अतः मास्को विश्वविद्यालये तु अतिथि आचार्य भवितुम् अर्हति श्रीलंका विश्वविद्यालये विभागाध्यक्ष संस्कृतपाली विभागस्य आचार्यस्तत्र भवितुम् अर्हति किन्तु भारतेपि ये जनाः विदुः जवाहरलाल नेहरू जानाति स्म यत् कीदृशः अयं पण्डितः वर्तते तेन सख्यम् आसीत् जवाहरलाल नेहरुणा सह महत् सख्यम् राहुल सांकृत्यायनस्य आसीत् जयप्रकाश नारायणेन सह तस्य सख्यम् महत् आसीत् एतैः सह कार्यं कृतवान् स्वतन्त्रतासङ्ग्रामे जयप्रकाश नारायणेन सह नरेन्द्रदेवेन सह अन्यैश्च ये नेतारन् ये स्वतन्त्रतासङ्ग्रामान्दोलनकारिणः आसन् तैः सह असौ कार्यं तत्र आन्दोलने उद्यमं कृतवान् संस्कृतेपि ये केचन संस्कृतज्ञाः ते ये जानन्ति स्म तस्य महापाण्डित्यं यथा काशी संस्कृतसभा वेत्ति स्म तथैव आल् इण्डिया ओरियण्टल् कान्फ्रेन्स् वडोदरा सत्रे असौ त्रयस्त्रिंशदुत्तर ऊनविंशशततमे वर्षे 1933 मध्ये जनरल् प्रेसिडेण्ट् महाध्यक्षः निर्वाचितः इति तिब्बतन् वर्गः यः आसीत् तस्मिन् सम्मेलने आल् इण्डिया ओरियण्टल् कान्फ्रेन्स् अखिल भारतीय प्राच्यविद्यासम्मेलने तस्य तिब्बतन् वर्गस्य असौ अध्यक्षः निर्वाचितः तदानीं के पी जायसवाल् वर्यः असौ वस्तुतः महाध्यक्षः आसीत् अनन्तरं बहु तस्य जीवनपरिचयं त्यक्त्वा यत् प्रकरणं वर्तते प्रासङ्गिकं यद् वर्तते तद् अनुसरामः भारतीय नवजागरणे स्वतंत्रता संग्रामे तस्य अवदानस्य षट् पक्षाः सन्ति राहुल सांकृत्यायनस्य प्रत्यक्षं ब्रिटिश शासनस्य मुखरः विरोधः तेन कृतः मुहुर्मुहुः कारागारे निक्षिप्तः यथा अहं जानामि प्रायशः त्रिवारं एकवारं सार्धद्विवर्षाणां कृते अनन्तरं च द्विवर्षाणां कृते अनन्तरं च कस्मैचित् कालाय असौ कारागारे निक्षिप्तः महत्या यातनाः तेन सोढाः अनन्तरं च इति एकः पक्षः वर्तते काङ्ग्रेस् दलस्य सदस्यः अनन्तरं च छप्रा काङ्ग्रेस् जनपद काङ्ग्रेसस्य अध्यक्षः अखिलभारतीयकाङ्ग्रेसस्य महासमितेः सदस्यः जातः आसीत् अनन्तरं च स्वराजदलं यत् निर्मितं मोतिलाल् नेहरूवर्येण तस्यापि सदस्यः असौ आसीत् ब्रिटिश् शासनं तेन तस्मात् बिभेति स्म राहुल सांकृत्यायनः तादृशः नायकः सञ्जातः तदानीं बिहारदेशस्य ग्रामेषु येन आन्दोलन यानि आन्दोलनानि तेन कृतानि विशिष्य कृषकाणां जागरणाय यानि आन्दोलनानि कृतानि तेन तेन शासनं तस्मात् बिभ्यति स्म इति यदा तदानीन्तना ये समाचाराः वृत्तपत्राणि यदि अवलोक्यन्ते तदानीं राहुल सांकृत्यायनः कीदृशः महानायकः वर्तते इति ज्ञातुं शक्यते ये काङ्ग्रेस् नेतारः सन्ति तेपि जानन्ति यद् राहुल सांकृत्यायनः कीदृशः प्रभावशाली व्यक्तित्वसम्पन्नः नेता वर्तते जनाः तेन प्रभाविताः भवन्ति केवलं भाषणेन केवलम् आन्दोलनेन क्रान्तियात्रादि नेतृत्वेन नैव कार्यं करोति किन्तु साहित्येनापि प्रचारं करोति भोजपुरीभाषायां तस्य षट् नाटकानि ज्ञायन्ते सर्वाणि तानि नायकानि नाटकानि ब्रिटिश् शासनविरोधे कृषकाः कथम् उत्थिताः सन्ति इति विषयम् आदाय लिखितानि सन्ति तानि नाटकानि तेषाम् अभिनयः मुहुर्मुहुः सञ्जातः तदानीन्तने काले तस्य नाटकानि अत्यन्तं लोकप्रियाणि तस्य भोजपुरीगीतानि जगीयन्ते स्म क्रान्तिविषयकानि तस्य गीतानि इति एतादृशं तस्य कृतित्वं वर्तते अत एव कृषकाणां जागरणाय तेन प्रयासः कृतः इति द्वितीयः पक्षः वर्तते संस्कृते हिन्द्यां च क्रान्तिविषयकं जनजागरणसम्बद्धं च साहित्यं तेन प्रणीतम् इति तृतीयः पक्षः वर्तते तद्विषये यदि समयः भवति तर्हि अहं किञ्चित् वदिष्यामि अन्धविश्वासानां कुरीतीनां च निराकरणाय तेन महदुद्यमाः विहिताः अयमपि पक्षः विचारणीयः केवलं ब्रिटिश शासनान् मुक्तिरेव स्वातन्त्र्यप्राप्तिर्न भवति या स्वतन्त्रता इदानीम् अस्माभिः प्राप्ता सा वास्तविकी स्वतन्त्रता नैव वर्तते इति अवधेयं यावत् मानसिकी पराधीनता नैव अपयास्यति तावत् वास्तविकी स्वतन्त्रता
नैव भविष्यति। महात्मना गांधिना यह स्वराज स्वप्न वर्तते, सतु नैव साकारताम गतः। अस्माभिः स्वराजम् मानसिकः स्वराजः, स्वराज्य प्राप्तिर् नैव अस्माभिः विहिता। राजनीति की स्वाधीनता अस्माभिः गोरंडेभ्यः आंग्लेभ्यः प्राप्ता स्यात्, किंतु यावत् मानसिकं दास्यं वर्तते, यावत् कुरीतयः प्रचलन्ति, अंधविश्वासाः प्रचलन्ति, जनता जागरिता नैव वर्तते, शिक्षा यावत् न भवति, तावत् वास्तविकी स्वतंत्रता नैव अस्माभिः प्राप्ता इति वक्तुं शक्यते। एते ये स्वतंत्रता संग्राम सेनानिनः तदानीन्तना सन्ति, ते एतत् जानन्ति स्म यत् केवलं राजनैतिक स्वतंत्रताया प्राप्तये एव आन्दोलनं नैव करणीयम्, किंतु वास्तविकी या मानसिकी स्वतंत्रता वर्तते भारतीय जनताया, तदवाप्तये भी अस्माभिः इदानीमेव प्रयत्न करणीय, अन्यथा तो स्वतंत्रतायां राजनीतिक्यां स्वतंत्रतायां प्राप्तायामपि भारतं पराधीनमेव तिष्ठेत्। एतदेव भवति इदानीम्, एतदेव संजातम् यत् स्वतंत्रतायां प्राप्तायां भारतं वास्तविक दृष्ट्या तु पराधीनमेव वर्तते, अत्र एतत् कटु सत्यं वर्तते, सर्वैः नैव स्वीक्रियेत, किन्तु मया तु एतत् उद्घोष्यते। अतएव एते जनाः सन्ति तदानीन्तना महात्मा गांधी वा स्यात्, जयप्रकाश नारायणो वा स्यात्, अन्ये वा स्युः, ते जनतायाः जागरणाय जनतायां या या कुरीतयः सन्ति, ये ये अंधविश्वासाः सन्ति, तेषां निराकरणाय अपि चेष्टन्ते स्म। राहुल संकृत्यायन तत्र महद् उद्यमं कृतवान् इति अपरः पक्षः, चतुर्थः पक्षः तस्य स्वतंत्रता संग्रामांदोलने अवदानस्य वर्तते। पीड़िताया जनताया ब्रिटिश शासनेन अवस्कंदिताया जनताया सेवा इति अपरः पक्षः वर्तते। ये स्वतंत्रता संग्राम सेनानिनः वास्तविकाः तदानीम् आसन्, ते भूकंपः आगतः, जनता अत्यंतमेव दुर्भिक्ष पीड़िता वर्तते, महामारी प्रसृता, तत्र ते आंदोलनं त्यक्त्वा जनतायाः सेवां कुर्वन्ति। यावत् जनता नैव सेविता तावत् कथं स्वतंत्रतायाः संघर्षः फलितार्थः स्यात्। अतएव मुहुर्मुहुः पीडितायाः जनतायाः सेवाम् असौ तदानीं कृतवान्। प्रायशः प्लेग महामारी प्रसृता तदानीन्तने काले तेन महती सेवा कृता। कानपुरनगरे भूकंपः आगतः, तेन विपन्ना संजाता सामान्या जना, तेषां सेवाई तेन अभियानं प्रवर्तितं। अनन्तरं च ओघा आगतः, बाढ़ पीडितानां ओघ पीडितानां पीडितानां जनानां तदानीन्तने काले तेन सेवा कृता। अत्यन्तं महद् अवदानं वर्तते राहुल सांकृत्यायनस्य यत् भारतस्य यत् ऐतिह्यं वर्तते, विश्वस्य ऐतिह्य संदर्भे भारतीयस्य ऐतिह्यस्य भारतीयस्य इतिहासस्य भारतीयाया संस्कृते पुनराविष्कारः। यावत् वयं स्वकीयम् अतीतं नैव जानीमः, तावत् कथं वयं स्मः स्वतंत्रा इति वस्तुतः उद्घोषयितुं नैव शक्यते। अतएव विलुप्तग्रन्थानाम् अन्वेषणेन असौ महत्कार्यं कृतवान्, अनन्यसाधारणं, वस्तुतः अप्रतिममेव तस्य अवदानं वर्तते। ये ये विलुप्ताः ग्रन्थाः तेन पुनरुद्धृताः, तेषां तु कथैव रोमाञ्चकरी वर्तते, कथम् उद्धारं कृतवान् विलुप्तानां ग्रन्थानाम् असौ तिब्बत देशं चतुर्वारं गत्वा, कथं ते तत् विलुप्तस्य संस्कृतसाहित्यस्य उद्धारं कृतवान्। तत्र गत्वा महान्तः अन्तरायाः आसन् मार्गे, भिक्षुकस्य वेषं धृत्वा कथञ्चित् प्रविष्टः, छद्मवेषेण कथञ्चित् प्रविष्टः, तत्र विहारेषु गतवान्, नानापाण्डुलिपीनां प्रतिलिपिः कृतवान्, अथवा पाण्डुलिपीनां एकत्रिंशत् वेसरेषु पाण्डुलिपीनां निधयः तत्र वाहयन् कथञ्चित् अत्यन्तात् दुर्गमात् मात्रात् मार्गात् असौ परावृत्तः। 21 खच्चरों पर पाण्डुलिपियों की दुर्लभ जो स्क्रोल्स होते हैं उनको लेकर के वो आए अपनी एक यात्रा में। उस समय वो उन स्क्रोल्स की कीमत कई लाख रुपए थी, इस समय अरबों रुपए हो सकती है। तत्सर्वं साहित्यं तेन पटना संग्रहालये प्रदत्तम्, स्वसकाशे किमपि नैव स्थापितम्, संग्रहालयाय प्रदत्तम्, देशाय तेन सह महान् निधिः प्रदत्तः। सा कथा भारतीय नवजागरणे तस्य अप्रतिमं योगदानं व्यनक्ति, यतोहि यावत् अस्माकं महान् यः साहित्यनिधिर्वर्तते स नैव परिचीयते,
तावदपि वास्तविकी स्वतंत्रता अस्माभिः प्राप्ता इति वक्तुं नैव शक्यते। संस्कृत साहित्यस्य यः निधिः वर्तते, रामायणं वा महाभारतं वा वेदाः वा, तेभ्यः जनाः परिचिताः यदि सन्ति तर्हि कीदृशी स्वतंत्रता। अस्माकं देशस्य संस्कृतिः यदि न ज्ञायते तर्हि कीदृशी स्वतंत्रता। यद् महत् महान् यः निधिः लुप्तः आसीत् संस्कृत साहित्यस्य, बौद्ध दर्शनस्य ग्रन्थाः ये महान्तः ग्रन्थाः, येषां कारणात् विश्व दर्शन साहित्ये भारतस्य जगद्गुरुत्वेन वस्तुतः स्थानं स्यात्, तादृशाः ये ये ग्रन्थाः विलुप्ताः ते तेन पुनरुद्धृताः इत्यपि तस्य अवधानमेव वास्तविक स्वतन्त्रता प्राप्ति दिशि मम मतौ वर्तते इति केचन पक्षाः मया चर्चिताः। अनन्तरं च सक्रिय राजनीतौ तस्य अवधानं कीदृशं वर्तते तद्विषये किञ्चित् वच्मि। ऊनविंशतितमे वर्षे 1990 वर्षे सक्रिय राजनीतौ असौ निविष्टः। लाहोरे तदानीम् आसीत्, लाहोरे मार्शल् ला आरोपितं, ब्रिटिश् शासनेन मार्शल् ला आरोपितः, तस्य विरोधे असौ आन्दोलनं कृतवान्। अनन्तरं च महात्मनः गान्धिनः सत्याग्रहान्दोलने व्यापृतो अभवत्। तस्य राजनीतिक्यः ये गतिविधयः सन्ति तेषां चरणत्रयं वर्तते। प्रथमं चरणम् आरभ्यते ऊनविंशत्युत्तर ऊनविंशशततमात् वर्षात् सप्तविंशत्युत्तर ऊनविंशशततमं वर्षं यावत्, 1919-1927 वर्षं यावत् प्रथमं चरणं तस्य राजनीतिकगतिविधीनां, स्वतन्त्रान्दोलनविषयकगतिविधीनां वर्तते। असौ एकविंशत्युत्तर ऊनविंशशततमे वर्षे आन्दोलनं कृतवान्। द्वाविंशत्युत्तर ऊनविंशशततमे वर्षे अखिल भारतीय कांग्रेस महाधिवेशने भागं गृहीतवान्। अनन्तरं च छपरा नगरे कांग्रेस दलस्य महासचिवः जातः। द्वाविंशत्युत्तर ऊनविंशशततमे वर्षे अखिल भारतीय कांग्रेस दलस्य सामान्य समिते सदस्यत्वेन निर्वाचितः। छपरा नगरे ओघ पीडितानां जनानां कांग्रेस दल तत्वावधाने असौ सेवां कृतवान्। अनन्तरं च त्रयोविंशत्युत्तर ऊनविंशशततमे वर्षे ब्रिटिश शासनविरोधे छपरायां विहितस्य उग्रभाषणस्य कारणात् निगृहीतः, हजारीबाग कारागारे निक्षिप्तः। कारागारे वर्षद्वयं यावत् प्रायशः उवास, तत्र संस्कृते हिन्द्यां च प्रचुरं साहित्यं कारागारे वसता तेन प्रणीतं। संस्कृते क्रान्तिविषयकं साहित्यं किञ्चित् लिखितं, तत्सर्वं प्रायशः नैव प्राप्यते, तस्य विवरणं किञ्चित् किञ्चित् यद् उपलब्धं वर्तते तन्मया दीयते। अस्मिन्नेव वर्षे त्रयोविंशत्युत्तर ऊनविंशशततमे वर्षे काङ्ग्रेस् दलं विभाजितं, राहुल साङ्कृत्यायनः मोतिलाल् नेहरू चित्रञ्जनदास वर्याभ्यां यत् स्वराजदलं निर्मितमासीत् तस्मिन् सम्मिलितः अभवत्। द्वितीयं चरणं तस्य मध्ये मध्ये तिब्बतयात्रां करोति, यदा तत्र किञ्चित् राजनीतिकगतिविधिषु विरामः भवति, यथा तत्र चोरीचोरा सत्याग्रहे महात्मा गान्धिनः आन्दोलनं स्थगितं, यदिदानीम् आन्दोलनं न भविष्यति, सर्वे शान्ताः तिष्ठन्तु, एतादृशी हिंसा मया नैव सोढुं शक्यते। अत एव ये नेतारः सन्ति ते क्वचित् कारागारे सन्ति, क्वचित् च तूष्णीं तिष्ठन्ति। अयमपि पाण्डुलिपीनाम् अन्वेषणाय तिब्बतं गतवान्। प्रथमचरणं तस्य सप्तविंशत्युत्तर ऊनविंशशततमे वर्षे समाप्यते राजनीतिकगतिविधीनाम्। अनन्तरं द्वितीयं चरणं तस्य सक्रियराजनीतिगतिविधीनाम् अष्टत्रिंशदुत्तर ऊनविंशशततमे वर्षे आरभ्यते। तदानीन्तने काले कृषकाणां जागरणाय तेन महत् आन्दोलनं विहितं, कारागारे पुनः क्षिप्तः। चत्वारिंशदुत्तर ऊनविंशशततमे वर्षे सहजानन्द सरस्वतीपादैः सह मोतिहारी जनपदे कृषकाणाम् आन्दोलनस्य नेतृत्वं तेन कृतं। ये सहजानन्द सरस्वतीवर्याः आसन् तेपि महान्तः महापुरुषाः, स्वतन्त्रतासङ्ग्रामे तेषामपि असाधारणं योगदानं वर्तते। बहवः महापुरुषाः अस्माभिः विस्मृताः, यथा विरजानन्द सरस्वती,
यह स्वतंत्रता संग्राम सप्त पंचाशद उत्तर उनविंश शत वर्ष से आसीत। 1857 का स्वतंत्रता संग्राम मंगल पांडे इत्यादि का, तत्र प्रेरणा विरजानंद सरस्वती वर्य से आसीत। असौ तत्र खाप पंचायत सभा संबोधितवान, जनानाम उत्तेजनाय तत्र भाषणानि कृतवान। दयानंदस्य गुरुवर्य, दयानंदस्यापि तत्र अवधानं वर्तते। एतेषां संस्कृत पंडितानां संस्कृत सेवकानां सन्यासीनां वा यद अवधानं वर्तते स्वतंत्रता संग्रामे, तत् प्रायशः अस्माभिः नैव चर्च्यते। यतो हि ते किमपि राजनीतिकं पदं नैव लब्धवन्तः, परस्तात् ते सन्यस्ताः अभवन्। अतः तान् कोऽपि नैव स्मरति। विरजानन्द सरस्वती पादं का स्मरति? अतिमहद् अवधानं तस्य। गदर यद् जातं तत् तस्मिन् यद् वर्तते तत् प्रायशः जनाः नैव स्वीकुर्वन्ति। तस्मिन्नेव वर्षे चत्वारिंशदुत्तर ऊनविंशतितमे वर्षे 1940 वर्षे जयप्रकाश नारायण, नरेन्द्र देव, अन्ये च नेतार यद् आन्दोलनं कुर्वन्ति स्म, तत्र मुख्या भूमिका राहुल सांकृत्यायनस्य बभूव। अखिल भारतीय किसान सम्मेलनस्य अध्यक्षः असौ निर्वाचितः। आन्ध्रप्रदेशं गतवान्, तत्र पलाशानगरे आन्दोलनस्य नेतृत्वं कृतवान्। अनन्तरं च प्रयागनगरे भाषणं कुर्वाणः ब्रिटिश शासनेन पुलिसेन निग्रहीतः, सार्धद्विवर्षाय पुनः कारागारे निक्षिप्तः इति। प्रायशः त्रिचतुर्वारम् असौ कारागारं ब्रिटिश शासन विरोधं कुर्वाणः गतवान्। एवमेव तस्य चरित्रं सक्रिय राजनीतौ वर्तते। कृषकाणाम् आन्दोलनं कुर्वाणेन तेन अत्यन्तमेव कठिनाः यष्टिप्रहाराः सोढाः, मस्तिष्के भीषणः प्रहारः तस्मिन् आन्दोलने पुलिसेन पुलिसकर्मकरैः तस्य कृतः, तेन काचन क्षतिर्जाता। तदानीं तु युवा आसीत्, अतएव सा क्षति तेन सोढा। किंतु यदा षष्टिवर्षीय आसीत तत्परस्तात् तस्य मस्तिष्के यः व्रणरूढग्रन्थि आसीत् तस्मिन् यष्टिप्रहारं सः मानस्य सः ग्रन्थि पुनः तत्र पच्यते स्म। अनन्तरं तस्य प्रायशः यदा सप्ततिवर्षीय आसीत् तदा तस्य स्मृतिः लुप्ता इति काचन अत्यन्तमेव दुःखदा घटना वर्तते तस्तदीय जीवनस्य। एतादृशः मेधावी यत्किमपि एकवारम् अधीते तत्सर्वं स्मरति, निरन्तरं लिखति, अनवर्तं लेखनं करोति। प्रायशः भोजनकाले विरमति, यदा व्याख्यानं दातव्यं श्रीलङ्कायां कक्षासु तदा विरमति। अनन्तरं च निरन्तरं लेखनं करोति, प्रायशः 18 होरापर्यन्तं निरन्तरं लेखनं करोति। एतादृशी तस्य शक्तिः आसीत्, एतादृशी च तस्य स्मरणशक्तिः, मेधा अपि आसीत्। यद्यत् पठितं तत्सर्वं स्मर्यते, तत्सर्वं जनानां कृते लेखनेन तत्र अवधीयते, अवधानं तस्याः विधीयते इति चरित्रं तस्य वर्तते। द्वितीयः अपरः यः पक्षः वर्तते यद् हिन्दीभाषायां संस्कृते च क्रान्तिविषयकं जनजागरणविषयकं तस्य लेखनं वर्तते। संस्कृते तु लुप्तं, यतोहि अस्माभिः कापि चिन्ता नैव विहिता। ऊनविंशशते विंशशतकस्य पूर्वार्धे च यत् साहित्यं पण्डितैः क्रान्तिविषयकं प्रणीतं कविभिः, तस्य भूयान् भागः लुप्तः, सः केवलम् उल्लेखे ज्ञायते। यद् इयं पत्रिका आसीत्, अस्यां पत्रिकायां क्रान्तिविषयकाः संस्कृतलेखाः प्रकाश्यन्ते स्म, पत्रिकाणाम् अङ्काः प्रायशः इदानीं न लभ्यन्ते। यदि क्वचित् अन्वेषणं क्रियेत प्राचीनपुस्तकालयेषु क्वचित् लभ्येरन्। राहुल सांकृत्यायनस्यापि संस्कृते यद् तादृशं लेखनमासीत् तत्तु प्रायशः विलुप्तं। हिन्द्यां यानि पुस्तकानि तस्य वर्तन्ते, तुम्हारी इच्छा इति पुस्तकं वर्तते, अन्यान्यपि पुस्तकानि वर्तन्ते, जनजागरणसम्बद्धानि, ब्रिटिश शासन विरोधे च लिखितानि तानि क्वचित् वर्तन्ते। संस्कृते भाषणानि असौ ददाति स्म तदानीन्तने काले। मैसूरुनगरे केरलेषु दक्षिणेषु यदा गतवान् तदा तत्रत्याः जनाः हिन्दीभाषां नावगच्छन्ति, अयं
अभ्यासं करोति तेलुगु भाषाया तमिल भाषाया किन्तु स्वरं वक्तुं न प्रभवति किन्तु यदा पंडिताः सन्ति सभायां तदा संस्कृतेन भाषणं करोति इति बहुनाम भाषणानाम उल्लेखः तस्य प्राप्यते तानि भाषणानि लोकप्रियानि जायन्ते स्म इति असौ स्वकीयायाम् आत्मकथायां लिखति मेरी जीवन यात्रा इति तस्य आत्मकथा पुस्तकं वर्तते तत्र अनेन चर्चा स्वयं विहिता काव्यान्यपि कानिचित् तेन लिखितानि संस्कृते एका या पक्षा उज्जिता वर्तते तस्य चर्चां करोमि यद् मया कथितं यद् यावत् अंधविश्वासा कुरीतयः रूढ़ग्रंथयः सन्ति जनसमाजे तावद् वास्तविकी स्वतंत्रता प्राप्तुं नैव शक्यते असौ आबाल्यात् अंधविश्वासानां कुरीतीनां च विरोधं कृतवान् यदा एकादश वर्षीय आसीत् तदा पित्रा बलात् विवाहितः तेन विरोधः कृतः अस्य विवाह बाल विवाहस्य विरोधे अहं ग्रामं त्यजामि अनन्तरं नैव आगमिष्यामि पञ्चाशत् वर्ष देशीय यदा यावत् न स्याम तावदत्र नैव आगमिष्यामि इति प्रणं कृत्वा ग्रामं त्यक्तवान् तस्य पिता पृष्ठे प्रधावितः यत्तिष्ठतिष्ठ इति आह्वानं कुर्वाणा पृष्ठे धावति असौ धावन् रेलयाने आरूढः अनन्तरं च ग्रामं नैव आगतवान् यतोहि बालविवाह मया नैव सोढुं शक्यते इति विरोध प्रदर्शनाय कनेला ग्राममेव जन्मभूमिमेव त्यक्तवान् अनन्त पिता तदानीम् अनुभूतवान् यद् मया अतिचारः कृतः अयं पुत्रः निषेधयति स्म बलात् मया विवाहितः किन्तु किं कर्तुं शक्येत राहुल सांकृत्यायनः स्व आत्मकथायां लिखति यद् यया कन्यया अहं विवाहितः ताम प्रति महती सानुभूतिर मम वर्तते किंतु एतादृशम अनुबंधम अहम कर्तुम नैव शक्नोमि एतादृशम कंप्रोमाइज कर्तुम नैव शक्नोमि यासाम कुरीतीनाम रूढ़ीनाम विरोधम करोमि तैः सह अहम सम्मेलनम कथम कुर्याम इति तस्य एतादृशम दृढ़ व्यक्तित्वम व्यक्तिमत्त्वम वा आसीत अनंतरम अपि काली मंदिरे तेन अयोध्यायां पशुबलेः विरोधः कृतः तत्र छागा हन्यन्ते स्म कीदृशानि मंदिराणि सन्ति अत्र पशुबलेः दीयन्ते गावा हन्यन्ते अस्माभिः मुहुर्मुहु अस्माकं धर्मस्य विजय जोगुष्यते मंदिरेषु हिंसा भवति इदानीमपि भवति कीदृशानि देवमंदिराणि सन्ति सः कालः गतः यदा यज्ञेषु पशुबलिः भवति स्म इदानीं तु सः कालः न वर्तते इयं कुरीतिः सञ्जाता इदानीं पशुबलिः यस्मै कस्मै प्रयोजनाय भवतु सः तु कुरीतिर्वर्तते इदानीन्तने काले प्राचीनकाले शोभनं स्यात् तस्य कालस्य कथा अन्या वर्तते इदानीं तद्देशे तत्काले ये आचाराः तत्र साम्प्रतिकाः अभूवन् ते आचाराः इदानीं साम्प्रतिकाः न सन्ति तेन नरेन्द्रदेवस्य पिता आसीत् तत्र बाबु बलदेव प्रसादः सः सानुभूतिं धारयति स्म राहुल सांकृत्यायनेन सह तत्र आन्दोलनं तेन पशुबलेः विरोधे विहितम् अनन्तरं च संस्कृते बहूनि काव्यानि तस्य उल्लिखितानि उल्लेखाः केवलं प्राप्यन्ते तिब्बतयात्रायां काचन शुनि तेन सह यात्रां करोति स्म महान् स्नेहः तस्यां शून्यां तस्य राहुल सांकृत्यायनस्य सञ्जातः इयं मम सहचरी जाता इति तस्य भावना अभवत् सा सुनी हिमाच्छादिते प्रदेशे दिवं गता ताम् अधिकृत्य संस्कृते तेन कविता प्रणीता तस्या कवितायाः उल्लेखः प्रथमा च पंक्तिः सेंटुका इति तस्या नाम आसीत् सेंटुके स्मरामि त्वाम् इति काचन कविता तेन लिखिता सा तु इदानीं नैव प्राप्यते संस्कृते अनन्तरं च दलाई लामा महोदयम् अधिकृत्य पञ्चदश संस्कृतपद्यानि तेन प्रणीतानि तस्मै च प्रेषितानि इति उल्लेखः प्राप्यते तानि पद्यानि इदानीं तु न सन्ति क्वचित् दलाई लामा विहारेषु यत् साहित्यं स्यात् तत्र प्राप्तानि स्युः हजारीबाग कारागारे यदा असौ आसीत् तदानीं तेन दैनन्दिनी संस्कृते लिखिता तस्या दैनन्दिन्याः केचन अंशाः मेरी जीवन यात्रा इति पुस्तकस्य परिशिष्टे उद्धृताः सन्ति समग्रा दैनन्दिनी तु नैव लभ्यते तस्य यत् विलुप्तं साहित्यं तत्र सा
काल कवलिता जाता। तस्यामेव दैनंदिन्यां तिलक विषये संस्कृत कविता तस्य वर्तते। तस्य हस्ताक्षराणि किंचित् दुरुहाणि सन्ति, केचन कानिचित् अक्षराणि तत्र न अवबोधुं शक्यन्ते। अष्ट मंदाक्रांता छंदांसी तत्र संति। सा कविता यथा प्राप्ता तथा मया प्रकाशिता। स्वतंत्रता संग्राम में संस्कृत साहित्य का योगदान इति यत् पुस्तकं मम वर्तते। तत्र हजारीबाग कारागारे बक्सर कारागारे वा द्वाविंशदुत्तर ऊनविंश शततमे वर्षे निवसता राहुल सांकृत्यायन सांकृत्यायनेन तिलक महाशयस्य निर्वाणानन्तरं तेन तम अधिकृत्य इयं कविता प्रणीता आसीत्। अत्यंतं मार्मिकी कविता वर्तते। तस्य ये भावाः सन्ति तिलक महोदयम् अधिकृत्य तस्य स्वातंत्र्य यज्ञ यः आहुतिः वर्तते, या आहुतिः वर्तते तिलक महोदयस्य, तस्य श्रद्धांजलि स्वरूपम् इयं कविता प्रणीता वर्तते। दिव्यावाणी हृदय कुहरान् पावयन्ति सदा ते, सौम्याचारा सतिषु सकलान् माधुरीं मादयन्ते। निर्भीकास्ते गमन सरणौ सारथिन् सारथे सारथीनां, एकैकस्ते गुण उपकृते सक्षमो बालसूरे। इति बालसूर्यं तं कथयति। तिलक शब्दस्यापि व्यवहारः अत्र विहितः वर्तते। रमणीयाः कल्पनाः सन्ति। मार्मिक्या भावना तत्र अभिव्यक्तिं तेन नीताः सन्ति। अनन्तरं च दैनन्दिन्याः केचन अंशाः मया उद्ध्रियन्ते। तेन स्वतन्त्रान्दोलनविषये कीदृशी दृष्टिः तदानीं तस्य आसीत्। युवकः एव वर्तते, किन्तु स्वतन्त्रतासङ्ग्रामः कथं प्रचलेत्, के उपायाः करणीयाः इति सर्वं संस्कृते दैनन्दिन्याम् असौ टङ्कयति लिखति। तो ते केचन अंशाः मया पठ्यन्ते। 17 मार्च दिनांके, मार्च मासस्य 17 दिनांके द्वात्रिंशदुत्तर ऊनविंशशततमे वर्षे हजारीबाग कारागारे दैनन्दिन्याम् इयं प्रविष्टिः तस्य वर्तते। अस्मिन् आन्दोलने मनागपि सफलीभूता जनता अग्रे, भीष्मप्रयत्नेऽपि संकुचित मनस्का न भविष्यति इति विश्वासः तेन प्रकटीकृतः वर्तते। अनन्तरं च चतुर्दश सूत्रीया योजना तेन प्रकल्पिता, यत् ग्राम स्वराज योजना इति वक्तुं शक्यते। सत्याग्रहान्दोलनानन्तरं यदि स्वातन्त्र्यं लभ्यते तर्हि ग्रामाणां स्वराज्यं कथं स्यात् इति काचन परिकल्पना अत्र तेन विहिता वर्तते। कीदृशी तत्र कल्पना वर्तते एतादृशानां स्वतन्त्रतासङ्ग्रामसेनानीनां, यत् ग्रामे स्वराज्यं स्यात्, ग्रामेषु स्वराज्यं स्यात् यथा महात्मा गान्धी कथयति स्म। ते चतुर्दशानि तानि सूत्राणि तेन अत्र उल्लिखितानि सन्ति। दैनन्दिन्यां संस्कृते इयं प्रविष्टिः वर्तते, हिन्दीभाषायां नैव लिखितम् इति तु अवधेयं, यत् अन्तरङ्गाः मनोभावना आन्तरिक्याः मनोभावनाः याः सन्ति ताः मनोभावनाः संस्कृते प्रकटीकरोति, दैनन्दिन्यां लिखति। बहुभिः संस्कृते दैनन्दिनी नैव लिखिता। पद्यानि बहवः गुम्फन्ति, पद्यानि रचयन्ति, श्लोकास्तु तत्र छन्दोबद्धाः सन्ति, ते निस्सरन्तु, किन्तु यदि दैनन्दिनी लिखति तर्हि तस्य अन्तरङ्गा भाषा संस्कृतं स्यात्। स्वल्पैः जनैः दैनन्दिनी संस्कृते लिखिता, यद् अन्तर्मनसि विचारयति तत् दैनन्दिन्यां प्रकटीकरोति। अन्यथा तु ये परकीया भावनाः तान् प्रकटीकुर्वाणाः सन्ति, श्लोक रचनपटवः बहवः सहस्रशः सन्ति एव। अत एव दैनन्दिनी संस्कृते तेन या लिखिता, तत्र ग्रामस्वराजयोजनायाः परिकल्पना तेन कृता। प्रथमं सूत्रं वर्तते सत्यावकाशे तदेव क्षेत्रं, द्वितीय तु कृतेऽपि सन्नद्धिः कर्तुं शक्यते। सेकेण्ड् क्राप् कथं भवेत् इति तत्र सूत्रं। कृषिप्राधान्यहानिरपि स्यादस्य देशस्य, कृषिप्राधान्यहानिरपि यथा न स्यात् तथा प्रयासः करणीयः, अयं कृषिप्रधानः देशः वर्तते। कथं कृषकाणां जागरणं स्यात् इति, तस्य कृते आलस्यं ते परित्यजेयुः इति तस्य कृते सूत्राणि कानिचित् दत्तानि सन्ति। यन्त्राणि अपि क्वचित् ते उपा दद्युः इत्यपि तत्र असौ कथयति। श्रमिकाणां कृषकाणां च सम्बन्धः कीदृशः भवेयुः इत्यपि तत्र विचारः कृतः। तत्र शौचालयाः निर्मेयाः,
यत् यत् कृषकाः श्रमिकाः कार्याणि कुर्वन्ति इत्यपि तत् सूत्रं दत्तं यन्त्रमुक्तिपयःप्रक्षालितमूत्रनालिकाः इति पुरुषोत्सर्गश्च बहु मृत्तिकप्रधानपूर्वः इति सूत्रद्वयं वर्तते। तत्र चिकित्सालयाः स्युः ग्रामे ग्रामे इति तत्र सूत्रं वर्तते। स्त्रीणां कृते एते एते प्रबन्धाः करणीयाः, बालकानां कृते एते एते प्रबन्धाः करणीयाः इति तत्र परिकल्पना वर्तते। इयं ग्रामस्वराज परिकल्पना तेन सूत्रबद्धा विहिता संस्कृतदैनन्दिन्याम्। अनन्तरं च स्वप्ने संस्कृते तेन स्वप्नः दृष्टः इत्यपि दुर्लभम्, अयमपि दुर्लभः प्रसङ्गः वर्तते। तस्य यः जीवनी लेखकः वर्तते गुणाकर मुले, असौ कथयति यद् द्वात्रिंशदुत्तर ऊनविंशशततमे वर्षे षोडशाप्रेल दिनाङ्के रात्रौ तेन संस्कृते स्वप्नः दृष्टः, क्रान्ते स्वप्नः तेन संस्कृते दृष्टः। वयं संस्कृते व्याख्यानं कुर्मः, संस्कृते पद्यानि रचयामः, किन्तु संस्कृते स्वप्नं तु नैव अवलोकयामः। केवलं द्वयो विषये मया ज्ञायते, महर्षि महायोगी अरविन्दः तेन संस्कृते स्वप्नः दृष्टः, भवानी भारतं संस्कृतकाव्यं तस्य स्वप्नाविष्टदशायां स्फुरितं, कारागारे प्रातःकाले असौ नवतिपद्यानि भवानी भारती काव्यस्य लिखितवान्, एतदपि क्रान्तिकाव्यं वर्तते, महत् क्रान्तिकाव्यं वर्तते, महर्षेः महायोगिना अरविन्दस्य संस्कृते लिखितं, सः संस्कृते स्वप्नं पश्यति स्म। अयं च राहुल सांकृत्यायनः संस्कृतपण्डितेन पण्डितत्वेन प्रायशः न परिचीयते, असौ संस्कृते स्वप्नं पश्यति, क्रान्ति भवति देशे इति स्वप्नं संस्कृते पश्यति, तस्य विवरणं लिखति अनन्तरं दिने दैनन्दिन्याम्। अयं स्वप्नः संस्कृते एव अवलोकितः इत्यपि असौ लिखति। एतं स्वप्नम् आदाय संस्कृते महाकाव्यं प्रणयामि इत्यपि सङ्कल्पः तेन कृतः। तस्य महाकाव्यस्य चत्वारः पञ्च वा सर्गाः तेन प्रणीताः इत्यपि असौ तत्र मेरी जीवन यात्रा इति पुस्तके लिखति। यस्यां पुस्तिकायां ते चत्वारः पञ्च वा सर्गाः लिखिताः आसन्, सा एकस्मै जनाय मया कारागार मुक्तिसमये दत्ता, यदियं सावधानं रक्षणीया, तेन जनेन सा क्वचित् भ्रष्टा लोपिता वा, तद् महाकाव्यं नैव इदानीं लभ्यते। किन्तु अनन्तरं संस्कृते यः स्वप्नः तेन दृष्टः, तं स्वप्नम् अधिकृत्य हिन्दीभाषायां 22वीं सदी इति उपन्यासम् असौ प्रणीतवान्। महान् उपन्यासकारोऽपि वर्तते, महान् कथाकारः वर्तते, हिन्दीभाषायाः साहित्यकारः वर्तते, वल्गा से गंगा इति प्रसिद्धं पुस्तकं कथासाहित्यस्य तस्य वर्तते, सिंहसेनापतिः इत्याद्याः उपन्यासाः तस्य महान्तः उपन्यासाः सन्ति। किन्तु तदानीन्तने काले सप्तदशोत्तर ऊनविंशशततमे वर्षे रूसदेशे क्रान्तिः सञ्जाता, जार शासनात् रूसदेशः विमुक्तः अभवत्। रूसदेशे यथा क्रान्तिः सञ्जाता तथा अस्माकमपि देशे क्रान्तिर्भविष्यति इति स्वप्नं बहवः पश्यन्ति स्म। ये वामपथविचारैः प्रभाविताः आसन्, अयमपि वामपथविचारैः प्रभाविताः, ते एतं स्वप्नं पश्यन्ति स्म यद् रूसदेशीयक्रान्तिवत् अस्माकं देशेऽपि क्रान्तिः स्यात्। तादृश्याः क्रान्तेः स्वप्नः संस्कृते मया दृष्टः इति तस्य विवरणम् असौ दैनन्दिन्यां संस्कृते एव लिखति। स्वप्ने अपश्यं यद् रूस वोल्शेविक सेना युद्धानन्तरं कृष्णपर्वतमुल्लङ्घ्य आगता, यत् यत् सेना व्रजति तत्र तत्र जनाः साहाय्यपराः भवन्ति, रूसदेशीया क्रान्तिवीराणां सेना प्रविष्टा अङ्ग्रेजशासनस्य विरोधाय जनता भारतीय जनता स्वागतीकुरुते इति स्वप्नः मया दृष्टः। तत्र पम्फ्रेट् इत्यादिकं ते वितरन्ति, विमानेन सूचनमपि तत्र निक्षिपन्ति, न वयं युष्मान् शासितुम् आगताः, परैः पीडितानां भवताम् उद्धार एव अस्माकं लक्ष्यम्। ते सैनिकाः कथयन्ति यत् भारतीयजनतायाः ब्रिटिश् शासनात् मुक्तिरेव अस्माकं लक्ष्यम्, अत्र शासनं कर्तुं वयं नैव आगताः इति इत्यादिकं विवरणं, तत्र विस्तृतं विवरणं तस्य स्वप्नस्य तेन दत्तं वर्तते इति तस्य क्रान्तिविषयकं संस्कृते लेखनं वर्तते। अनन्तरं च इदानीं बहु परित्यजामि, समयस्तु न तथा वर्तते, समयः स्वल्पः भवद्भिः दत्तः, महान् अयं विषयः, विषयेन सह न्यायः कर्तुं न शक्यते एतावति स्वल्पे काले। दैनन्दिन्याः तस्य संस्कृतदैनन्दिन्याः बहवः अंशाः अत्र सन्ति, ते मया अन्यत्रापि नैव प्रकाशिताः, यत् पुस्तकं मम वर्तते तत्र दैनन्दिन्याः इमे अंशाः मया नैव
दत्ता अतीव दुर्लभ अंश अयं वर्तते तस्य संस्कृतलेखनस्य किन्तु आस्तां तावत् इदानीं किञ्चित् पञ्चनिमेषात्मके काले विलुप्तस्य साहित्यस्य यथा उद्धारः तद्वारेण देशसेवा यथा राहुल सांकृत्यायनेन वीता तद्विषये अहं चर्चां करोमि। प्रायशः त्रिवारम् असौ तिब्बत देशं बहून् संकटान् सम्मुखीकुर्वन् गतवान्। बौद्धविहारे लासानगरे एकवर्षं यावत् उषितवान्। नैकासां पाण्डुलिपीनां प्रतिलिपिः स्वयं निर्मितवान्। मूलपाण्डुलिपिरपि आनिनाय तत्र ये ग्रन्थाः तेन पुनरुद्धृताः तैः विश्वसाहित्यस्य अनुपमः कश्चन निधिः पुनराविष्कृतः सञ्जातः इति वक्तुं शक्यते। तस्मात् ततः प्राक् एते महान्तः दार्शनिकाः केवलं नाम्ना ज्ञायन्ते। दिङ्नागस्य ग्रन्थः नाम्ना ज्ञायते, असगस्य ग्रन्थः नाम्ना ज्ञायते, धर्मकीर्तेः ग्रन्थः केवलं नाम्ना ज्ञायन्ते। एते महान्तः दार्शनिकाः सन्ति, ये अस्माकं वैदिकन्याय विद्वांसः सन्ति, तेभ्यः कथम् एतेषां शास्त्रार्थः सहस्राब्दं यावत् प्रवर्तितः। तेनैव वस्तुतः भारतदेशस्य दर्शने काचन महती उन्नतिः सञ्जाता। यावत् वादः प्रावर्तत एकसहस्राणि वर्षाणि यावत् प्रायशः बौद्धन्यायिकैः गौतमीयनैयायिकानां वादः प्रावर्तत, महान् वादः सञ्जातः। तेन वादेन महती समुन्नति दार्शनिकविचाराणां सञ्जाता, महान्तः दार्शनिकाः प्रादुर्भूताः। बौद्धन्यायिकानां ग्रन्थास्तु विलुप्ताः, गौतमीयनैयायिकानां ग्रन्थाः सन्ति, किन्तु यावत् बौद्धनैयायिकानां ग्रन्थाः न प्राप्यन्ते तावत् कथं ज्ञातुं शक्यते यत् कीदृशी दार्शनिकी समुन्नतिः तदानीन्तने काले आसीत्। अत एव प्रायशः एकस्य सहस्राब्दस्य यत् साहित्यं तस्य महान् निधिः तेन पुनराविष्कृतः। एते ग्रन्थाः देवनागर्यामपि नैव प्राप्यन्ते स्म, भोटलिप्यां वा सन्ति अथवा भोट भाषायां टीका आसन्। तो टीका अवलोक्य मूलग्रन्थस्य पुनरुद्धारः, यतो हि टीकायां मूलग्रन्थस्यापि पाठः प्रदीयते। एतत् महत् कार्यं वर्तते। प्रायशः धर्मकीर्ते पञ्चग्रन्थाः तेन पुनरुद्धृताः, अन्यथा ते सर्वथा दुर्लभाः आसन्। वादन्यायः भोटभाषातः संस्कृते पुनः तेन उद्धृतः। हेतुबिन्दुः धर्मकीर्तेः दुर्वेकमिश्रकृतटीकासहितः भोटभाषातः पुनः तेन संस्कृते उद्धृतः। दिङ्नागस्य न्यायबिन्दुः अयं महान् दार्शनिकः दिङ्नागः, दुर्वेकमिश्रकृतटीकासहितः भोटभाषातः तेन संस्कृते पुनरुद्धृतः। धर्मकीर्तेः प्रमाणवार्तिकम् अत्यन्तमेव महनीयः ग्रन्थः वर्तते बौद्धन्यायस्य, सः मूलग्रन्थः तेन भोटभाषातः पुनः उद्धृतः। वार्तिकालङ्कारः प्रज्ञाकरगुप्तस्य, सोऽपि तेन पुनः उद्धृतः। एवमेव अन्येपि बहवः ग्रन्थाः, न केवलम् एते ग्रन्थाः। असगस्य योगाचारभूमिः, प्रमाणवार्तिके वार्तिकालङ्कारटीका इत्याद्याः बहवः ग्रन्थाः तेन उद्धृताः सन्ति। महती सेवा तेन देशस्य इत्थं विहिता वर्तते। एतदेव उक्त्वा अहम् अत्र विरमामि। सर्वेभ्यो धन्यवादः।